பூமாதேவி என்பர்கள் அனைவருக்கும் வணக்கம் இந்த நாளும் இனி வரப்போகும் நாட்களும் அனைவருக்கும் இனிமையானதாக அமைய வாழ்த்துக்கள் நாளை மகாலயபட்ச பஞ்சமியில் பெண்கள் நாகதேவியை வழிபாடு செய்தால் குடும்ப நலன் சந்தான பாக்கியம் வம்ச வளர்ச்சி பித்ருதோஷ நிவர்த்தி கிடைக்கும் பெண்கள் நாளை நாகதேவியை வழிபாடு செய்து அனைத்து பலன்களையும் பெற வேண்டும் என்று பிரார்த்திக்கிறேன் இன்றைய பதிவினில் நாம் நாகஸ்தோத்திரம் ஸ்தோத்திரம் மற்றும் நாமாவளியினை பாராயணம் போகிறோம் ஸ்ரீ நாகஸ்தோத்திரம் அனந்தம் வாசுகிம் சேஷம் பத்மநாபம் ச கம்பலம் சங்கபாலம் திருதராஷ்டிரம் தக்ஷகம் காளியம் ததாம் பலஸ்ருதி एतानि नवनामानि नागाणां महात्मनां सायङ्काले पठेन् नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकाः सर्वभाता विनिर्मुक्थ सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च यत् पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत् ॐ नागराजाय नमः प्रायामि नमस्करोमि इति नवनागस्तोत्रम् सम्पूर्णम् श्रीमानसदेवीस्तोत्रम् महेन्द्र कृतम् देवी, देवी त्वां स्तोमिच्छामि साध्वीनां प्रवरां परां परात् परां च परमां नहि स्तोदुं शमोऽधुना स्तोत्राणां लक्षणं वेदे स्वभावाख्यानतत् परम् न क्षम प्रकृति वक्त गुणा तव सुव्रते शुद्ध सवू कोपि विवर्जिता न शो मुनिस्ते न्यक्तया चयात मै पूजिता साध्वी जननी चता दिति दया रूपा चगिनी सूपा यता प्रसू त्वया मे रक्षिता प्राणा पुत्रधारा सुरेश्वरी अहं करोमि त्वां पूज्यां मम प्रतीक्ष्य वर्धते नित्यं यद्यपि पूज्या तं भवेत्र जगदम्बिके तथापि तव पूजां वै वर्धयामि पुनः पुनः ये त्वामाषाढसङ्क्रान्त्यां पूजयिष्यन्ति भक्तितः पञ्चम्यां मनसाख्यायाम् आसान्ते वा दिने दिने पुत्रपौत्रादयस्तेषां वर्धन्ते च धनानि च यशस्विन कीर्तिमन्तो विद्यावन्तो गुणान्विताः ये, विद्या ये त्वां न पूजयिष्यन्ति निन्दन्त्य जानतो जनाः लक्ष्मीः न भविष्यन्ति तेषां नागभयं सदा त्वं स्वर्गलक्ष्मी स्वर्गे स वैकुण्ठे कमला नारायणं सो भगवान् जरत्कारुर्मुनीश्वरः तपसा तेजसा च मनसा ससृजे पिता अस्माकं रक्षणायैव तेन त्वं मनसा बिदा मनसा देवी तु सक्ता चात्मना सिद्धयोगिनी तेन त्वं मनसा देवी पूजिता वन्दिता भवे यां भक्त्या मनसा देवा पूजयन्त्य निशम्भृशं तेन त्वां मनसा देवीं प्रवदन्ति पुराविदः सत्त्वरूपा च देवी त्वं सस्वत्सत्त्वनिषेवया यो हि यद्भावयेन् नित्यं सतं प्राप्नोति तत्समम् इदं स्तोत्रं पुण्यबीजं तां सम्पूज्य च यक्पटेन् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च विषं भवेत् सुधातुल्यं सिद्धस्तोत्रं यदा पठेत् पञ्चशैलजपेनैव सिद्धस्तोत्रो भवेन्नरः सर्पसायी भवेत् सोऽपि निश्चितं सर्पवाहनः इति श्रीमानसादेवीस्तोत्रं नागदेवी नागदेवीनामावळि ॐ नागायै नमः ॐ नागराज्यै नमः ॐ पण्डक्यै नमः ॐ पण्डकेश्वर्यै नमः ॐ महानाक्यै नमः ॐ अनन्द्यै नमः ॐ वसुज्ञै नमः ॐ चक्रनाक्यै नमः दक्षिणा्य नम ओं कर्कोटक्य नम ओम पद्मनाक्यम ओ ओम महानाकिि नम ओं महाना पन्नखमात्रे नम ओं ओम ओं नमः

ॐ नागदेव्यै नमो नमः पन्नगमाते नमो नमः अनन्तवासुकिचक्रकर्कोटके नमो नागराज्यै नमो नमः नमस्कारश्लोकं नागदेव्यै नमस्तुभ्यं नमस्ते पण्णकेश्वरी रक्ष मां सर्वथा मातर्कुलदोषनिवारणी